अभावे कार्यस्य अभावः इति वक्तव्यं परन्तु तादृशी स्थितिरेव न सम्भवति यतः यत्र चक्षुर्नास्ति तत्र चक्षुर्विषयसन्निकर्षरूपकारणं न स्यात् एवञ्च चक्षुर्व्यतिरिक्त सकलकारणसमवधाने चक्षुषः अभावे कार्यस्य अनुत्पादः चक्षुर्जन्य अतिरिक्त तत् चक्षुर्जन्यो वा भवता श्रूयताम् अल्ल अस्माकम् अपेक्षा अतिरिक्तम् इत्यत्र किं विशेषणमिति ज्ञातव्यं तत्र दोषः अस्ति आगच्छामि तत्रापि दोषो वर्तते एवञ्च कारणत्वमेव यदा ग्रहीतुं न शक्यते तदा कारणत्वं तु दूरे कारणत्वं कथं ग्रहीतुं शक्यते इतरकारणसत्त्वे कारणत्वग्राहकमेव नास्ति तर्हि तदुपरि भवदीयपक्षतः समाधानं चक्षुर्व्यतिरिक्त सकलकारणसमवधाने इत्यत्र चक्षुर्जन्य चक्षुरेतद् व्यतिरिक्त सकलकारणसमवधाने इति भवता उच्यते न न प्रत्यक्षं प्रति एतत् सकलकारणं तदेव खलु कारणसमवधाने इत्युक्ते तदेव खलु यथा चक्षुः एवञ्च तज्जन्यम् एतद्वयं व्यतिरिच्य यत्र सकलकारणसमवधानं वर्तते तत्र तादृशव्यतिरेक अन्वयव्यतिरेकाभ्यामेव यदि चक्षुषः कारणत्वं गृह्यते चेत् तदा चक्षुषः चक्षुर्जन्यसन्निकर्षस्यापि तुल्यं कारणत्वं गृहीतं भवति अत्र इदमेव कारणम् अद तद् तत् कारणं न इति अत्र इदं नास्ति न स्यास्य कारणत्वं जन्यस्य जन्य व्यापारत्वम् इति अनन्तरं निश्चयः कारणत्वं तु व्यापारस्य चेत् एवं समानम् अर्हति प्राग्वृत्तित्वमपि न भवितुमर्हति यत्र कुलालपितापि सन्निहितः कुलालः घटं करोति कथम् अन्यथा सिद्धः तत्र कथम् अन्यथा सिद्धः तत्र किं जातं अन्यत्र मम उक्तस्य किम् उत्तरं दत्तं न दत्तम् अतैः एतदुक्तं मया सिद्धिः कथं निर्णयः तु प्रकृतः विषयः एव अनुवर्त्यमानो वर्तते अन्यथा सिद्धिः लोकव्यवहारानुसारेण अनुसर्तव्यः कस्य अन्यथा सिद्धिः कस्य कारणत्वं कस्य कर्णत्वम् इति लोकव्यवहारानुसारेण चक्षुषः सन्निकर्षस्य लोकव्यवहारे कुलालपितुः उत्तरं जातम् किमिति कुलालपितुः शास्त्रं व्यर्थं यदि लोकादेव सर्वं सिद्ध्यति लौकिकविचारः शास्त्रीयः क्रियमाणः वर्तते सः व्यर्थः अस्माकं शब्देव विवादस्य प्रमाणप्रमेयविचारः शास्त्रे कृतः वर्तते कति प्रमाणानि इत्यादि एतत् सर्वं लोकसिद्धं तर्हि व्यर्थं तावत् लोकसिद्धं अस्माकं विवादः कुत्र अस्ति अव्यव यदि अङ्गीक्रियते चेदपि शाब्दबोधात् अव्यवहितपूर्वं विद्यमानः पदार्थ अवबोधः तत्र प्रतिपत्तिर्नास्ति यदि व्यापारत्वम् अङ्गीक्रियते इत्यस्मिन् मतेपि तत् प्राक् विद्यमानः शब्दावबोधः शब्दस्य ज्ञानस्वरूपः अवबोधः एवञ्च साक्षात् कारणत्वम् एव करणत्वम् इत्यभिप्रायेण इमे वदन्ति अस्माकमपि न साक्षात् कारणत्वं पदज्ञानस्य यदि अङ्गीक्रियते यद्यपि पदार्थोपस्थितिर्नाङ्गीक्रियते यदि अङ्गीक्रियते चेदपि पदार्थोपस्थितिं द्वारीकृत्य इदं कारणम् अर्थात् कोऽभिप्रायः पदाज्ञानां पदार्थोपस्थितिं जनयन्ति पदार्थोपस्थितिश्च वाक्यार्थबोधं जनयन्ति इति व्यापारः एवञ्च दण्डः चक्रभ्रमणं करोति चक्रभ्रमणेन च घटो जायते किं निषिध्यते भवद्भिः दण्डरूपस्य क्रियते दण्डशब्दवाक्यार्थं न क्रियते दण्डरूपस्य घटकारणत्वं कथं एवञ्च अस्माकम् आशयः शब्दः किं शब्दज्ञानं किम् इति दण्डरूपस्य घटकारणत्वं कथं वार्यते दण्डरूपस्य दण्डस्य यद् रूपं वर्तते तस्य घटं प्रति कारणत्वम् अस्ति न वा घटं प्रति कारणत्वम् अन्यथा सिद्धं तस्य नास्ति खलु भवदुक्तरीत्या अन्वयव्यतिरेकाभ्यां तस्य कारणत्वं सिद्ध्यति दण्डेनैव सिद्धे कथं यतः भवता व्यतिरेकः कथं प्रदर्शनीयः यत्र दण्डः नास्ति किम् अन्यथा सिद्धं किम् अनन्यथा सिद्धम् इति कथं निर्णेयम् तत्र लोकाः प्रष्टव्याः
तत्र मीमांसकानामपि अप्रामाण्यं स्यात् एकस्यापि प्रश्नस्य उत्तरं नास्ति अग्रे एव गमनं कृतं नैयायिकाः लोक तत्र लोकत्वेन प्रसिद्धाः नैयायिकैः यत्कारणमिति अङ्गीक्रियते नैयायिकैः यत्करणमिति अङ्गीक्रियते तदिदानीम् अङ्गीकृत्य शब्दस्य तादृशकारणत्वं तादृशकरणत्वम् अस्ति वा नास्ति वा इदानीमेव विचारः एवञ्चेत् लोकप्रसिद्धि अतिक्रमः कृतः पदार्थस्मरणं विना शाब्दबोधस्वीकारे ततः प्रागेव अयं दोषः अस्ति अनेन सह पूर्यता पूर्णानन्तरम् उच्यतां भवति इदानीं नैयायिकैः कारणत्वेन इन्द्रिय प्रत्यक्षस्य प्रमाकारणत्वेन अङ्गीकृतम् अनुमानस्य व्याप्त्यादिद्वारा अनुमितिकरणत्वम् अङ्गीकृतम् एवम् अत्र शब्दस्य शाब्दबोधद्वारा पदार्थस्मृतिद्वारा एवं पदार्थस्मृतिद्वारा शाब्दबोधकारणत्वम् अङ्गीकृतम् तादृशकारणत्वं लोकसिद्धनैयायिकैः अथवा अन्यसिद्धान्तिभिः यादृशकारणत्वं शब्दानाम् अङ्गीकृतम् इदानीं तादृशकारणत्वं शब्दानाम् इतरप्रमाणानां तादृशकरणत्वं शब्दानाम् अस्ति वा नास्ति वा इति विचारवेलायां करणत्वशब्दार्थकः कारणं नाम किं करणत्वं नाम किम् इदानीं तु असङ्गतं इदम् असङ्गतं प्रमाणत्वं नाम प्रमाकरणत्वं तत्र करणत्वं नाम किम् इति प्रश्ने असङ्गतम् इति अयं वदति प्रत्यक्षस्य कीदृशं प्रत्यक्षस्य प्रमाणत्वं नाम किं प्रमाकरणत्वं यदि करणत्वम् अङ्गीक्रियते शब्दस्यापि करणत्वम् अङ्गीकृतं किं करणत्वं नाम किं सिद्धिर्नाम इति गमने अन्य सिद्धिर्नाम इन्द्रियस्य कारणत्वं इन्द्रियस्य अनुमानस्य च यादृशं प्रमाणत्वम् अस्ति तादृशं प्रमाणं शब्दस्य अङ्गीकरणयाः साक्षात् पूर्ववृत्तिः लोकसिद्धम् इति यदुच्यते लोको नाम किञ्चित् प्रमाणं केनचिदपि नोक्तं किन्तु चत्वारि वा त्रीणि वा षड् वा प्रमाणानि प्रमाणेन व्यवहारस्तु भ्रान्त्या सिद्ध्यति व्यवहारो नाम शब्दप्रयोगः तर्हि कुत्र अस्ति भवता एव इदानीं स्वामी तैरपि इदमपि अशुद्धं गृहीतं तैरपि अस्माभिरपि शाब्दबोधात् साक्षात् प्राग् विद्यमानं किञ्चित् ततः प्राग् विद्यमानं किञ्चित् इत्युक्तं ततः प्राग् विद्यमानस्य करणशब्दप्रयोगः उचितः इत्यस्माभिरुच्यते अस्माकं मतेपि पदार्थस्मृतिः कदाचित् अविद्यमाना एव नास्ति एव कारणमिति नास्ति एव अतः प्रमेयभेदः नायातः उपस्थितिः पदार्थोपस्थित्या शाब्दबोधः इति आवयोः ऐक्यमत्यम् अस्ति परन्तु कस्य करणत्वं कस्य व्यापारत्वम् इत्यत्रैव विवादः एतावानेव व्यत्यासः कोऽपि क्लेशः प्रमेयभागः अङ्गीकृतः अयं प्रमेयभागः स्वयमेव किञ्चित् कल्पयित्वा भवद्भिरपि पदज्ञानानन्तरं पदार्थस्य उपस्थितिः स्वीक्रियते पदार्थ उपस्थिति अनन्तरं च अल पदार्थ उपस्थिति अनन्तरं विवादः कुत्र प्रमेये विवादः नास्ति मया प्रारम्भे एव उक्तं शाब्दबोधो वाक्यार्थबोधात्मकः भवति इत्यत्र कस्यापि विवादो नास्ति परन्तु तत् कारणं किम् इत्यत्रैव विवादः अस्ति कारणं किं कारणं किं
तदेव प्रस्तुत कारणत्व विचारे क्रियमाणे अप्रस्तुतम् मास्तु मास्तु तर्हि कथं निर्णेतुं शक्यते मास्तु अत्र अत्र प्रश्नः एवमस्ति पदार्थ पद शाब्दबोधात् प्राक् किञ्चिदस्ति इति भवद्भिरुच्यते तदस्माभिरपि अङ्गीक्रियते ततः प्राक् किञ्चिदस्ति इति भवद्भिरुच्यते तदस्माभिरपि अङ्गीक्रियते तत्र विवादः अस्ति वस्तुगत्या विवादो अस्ति अन्वये शक्तिरस्ति नास्ति इत्यत्र विवादो अस्ति वस्तुगत्या अहम् एवं जानामि अन्वये शक्तिरस्ति इति केचन शक्तिर्नास्ति तत्र विवादे वादः कर्तव्यः एतत् कारणत्वशब्दार्थमात्रव्यत्यासेन शक्तिकल्पनस्यैव किं प्रयोजनं तदर्थमेव मया एतावत्पर्यन्तम् उक्तं तद् वक्तव्यं उक्तम् अस्माभिरपि तत्र समाधानम् उक्तं कारणत्वाक्य अर्थं मास्तु लोकव्यवहारसिद्धं कारणत्वम् इन्द्रियेपि वर्तते सन्निकर्षेपि वर्तते करणशब्दप्रयोगः कुत्र कर्तव्यः इत्येव विचारः अस्माभिः इन्द्रियमेव क्रियते इति अविवाहितपूर्वस्य सन्निकर्षे तर्हि करणशब्दव्यवहारे एव चर्चा शक्तिः कुत्र इत्यत्र परिवहनम् अपेक्षते शक्तिः कुत्र इति शक्तिः कुत्र स्वीकार्यः स्वीकार्या इति शक्तिरुक्तं खलु पदे कुत्र शक्तिरिति ते पृष्टं पदार्थे शक्तिरिति भवताम् अन्वये शक्तिः न जनकत्वशक्तिः पदा शाब्दबोधजनशक्तिः कुत्र अस्ति साक्षात् जननशक्तिरस्ति इदं विचार्य पदार्थोपस्थितौ आप्तवाक्यादेव स्वीकृतम् अन्विते शक्तिः इति न तु तत्र विचार्य स्वीकृतं शब्दस्य कारणत्वं नास्ति इति कथ्यते तर्हि सकल लौकिकव्यवहार वैदिकव्यवहारविरोधः शब्दस्य परम्पराकारणस्य इन्द्रियस्य कारणत्वं नास्ति इति सर्वथा अपलापो भवति करणत्वं कुत्र चर्चा भवतु इन्द्रियस्य सन्निकर्षस्य अव्यहितस्यैव व्यवहितस्य कर्णत्वं नास्ति यागस्य कर्णत्वं नास्ति तादृशपक्षे केवलं पुण्यस्यैव कर्णत्वं कारणत्वं नास्ति इति यदि कथ्यते सर्वलोकव्यवहारविरोधः सर्वैरपि कारणत्वम् अङ्गीकृतं न केवलं लौकिकैः वैदिकैः विद्वद्भिः सर्वैरपि कर्णत्वं पारिभाषिकं पारिभाषिकं करण पारिभाषिकं करणत्वम् अस्माभिरुच्यते पारिमाणिकं करणत्वं नास्ति इत्युच्यते पारिभाषिककरणत्वे विवादो भवति कारणत्वे विवादः अयुक्तः कारणमेव सर्वलोकव्यवहारविरोधः अगत्यानस्य कारणत्वं ते अङ्गीकृतवान् अङ्गीकृतं करणत्वं भवतु युष्माभि यादृच्छिकसंवादिनः प्रमाणत्वं पारिभाषिकं नास्ति करणत्वमस्ति पारिभाषिकं नियमेन कार्योत्पत्तिः यस्य सञ्जाति तत् कार्य यस्य सञ्जाति अनन्तरं नियमेन कार्योत्पत्तिः तादृशपारिभाषिकरणत्वं नास्ति अन्यविधकरणत्वं प्रत्येकं कार्यस्य करणजन्यत्वात् करणमस्ति करणं नास्ति लक्षणव्यत्यासः विभिन्नलक्षणकरणेन इन्द्रियस्य करणत्वस्तु भवद्भिर्यदुच्यते पर्यवसानमिति तद्वस्तुतः न जातं कथम् इति व्यापार अभान्तरव्यापारद्वारा आचार्याः करणत्वमिति एकपक्षः
शब्दप्रयोगः वर्तते शब्दप्रयोगस्य प्रयोजनं पदार्थोपस्थापनम् उपस्थापितपदार्थानां शाब्दबोधजननम् तत्र इदं यत् पदप्रयोगः वर्तते तस्य तु शाब्दबोधजनकत्वं नास्ति एवञ्च तुल्यम् इति न आगतम् श्रीचरणैः यथा उच्यते श्रीचरणैः तु सर्वं समञ्जसं भवतु इति कृत्वा उच्यते भवताम् अस्माकञ्च एता तथा नास्ति इति समञ्जसं न भवति इति अहं कथयामि भाट्टमते भवद्भिः पदप्रयोगोपि आवश्यकः पदार्थज्ञानमपि आवश्यकं शाब्दबोधं प्रति तर्हि करणत्वं कस्य भवतु इत्युक्ते भवद्भिः पदार्थज्ञानस्य उच्यते अस्माभिः पदज्ञानस्य उच्यते तावदेव विशेषः इति श्रीचरणैरुच्यते खलु परन्तु भाट्टमते एवं नास्ति यतः वाक्यार्थज्ञानं प्रति कारणत्वमेव नास्ति पदज्ञानस्य यदि अधिके न हेतर कारणत्वं खण्डते वा न वा शब्दस्य शाब्दबोधं प्रति खण्ड्यते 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 एवञ्च व्यत्यासः जातः भवता न व्यत्यासः अस्ति कारणत्वमेव नास्ति इदानीं व्यत्यासः एवञ्च शब्दस्य कारणत्वमेव नास्ति प्रयोजकत्वम् अस्ति प्रयोजकत्वमाण विरोधः भवद्भिरुक्तं तर्हि कारणानि अनेकानि वर्तन्ते इति भवद्भिः एतत् सर्वम् आवश्यकं भवति इति तावन्मात्रेण इतः परं कुत्र पूर्ववर्ती इति न भाट् भारतपूर्ववर्ती इति न इति नास्ति तस्य आवश्यकता सर्वम् आवश्यकमस्ति कुलालपितुः यथा आवश्यकता घटोत्पत्तौ तत् मया कारणप्रदर्शनार्थमेव उक्तं भवता एव ज्ञायते वस्तुतः पदज्ञानं यदस्ति तत् शाब्दबोधं प्रति कारणं न भाट्टमते इदं न मया अपसिद्धान्तः नोच्यते अतः एव भवता ज्ञातुं स्यात् इति कृत्वा मया एवं अतः एव परिवसनः अत्र वाक्यार्थः परिवसनः इति चिन्तयामि अतः तुल्यत्वा नास्ति न न न अत्र वाक्यार्थः परिवसनः अस्माकं सिद्धान्ते पदार्थस्मृतिर्मध्ये न अङ्गीक्रियते पदज्ञानस्यैव साक्षात् तत्र करणत्वमेव अङ्गीक्रियते न सम्यगेव फलायोगव्यवच्छिन्नं कारणं करणमिति न शक्तिस्मृतिद्वारा व्यापारपदसाधारणं करणमित्येव पदज्ञानं तत्र शक्तिस्मृतिद्वारा शाब्दबोधं जनयति अस्माकं सिद्धान्तः साक्षादेव भाट्टमते तु पदज्ञानं पदार्थोपस्थितौ चरितार्थमेव समाप्तं पदार्थज्ञानमेव साक्षादेव शब्दबोधं जनयति समीचीनं आकाङ्क्षादिज्ञानञ्च तत्र इदानीं वाक्यार्थज्ञाने इदं भवद्भिः वक्तव्यं पदार्थज्ञान वाक्यार्थज्ञानमध्ये आकाङ्क्षाज्ञानादिकमस्ति वा अस्ति तर्हि इदानीं पुनः फलायोगव्यवच्छिन्नमस्ति तदेव भवता मध्ये फलायोगव्यवच्छिन्नं कारणं करणम् इति करणत्वं न गतम् एवम् उच्यते वा न प्रश्नः तत्र अस्ति समीचीनं पदार्थज्ञानम् इदानीं सर्वेषामपि समानं भवति फलायोगव्यवच्छिन्नं कारणं किञ्चित् श्रूयता पदज्ञानोत्तरं बहु विलम्बेन भवति चेत् पदज्ञानं क्षणद्वयावस्थायि तन्नश्यति अतः समूहालम्बनात्मकं कल्प्यते इति कृत्वा अव्यवहितपूर्ववर्तित्वं सम्पाद्यते इदानीम् आकाङ्क्षायोग्यतादिज्ञानं पदार्थज्ञानेन सह समूहालम्बनरूपं वर्तते अस्य यतः आकाङ्क्षादिज्ञानं तु शब्देन न जायते तत् तद्विषयकत्वेन नाम इदं मया चिन्तितमस्ति स्वभिन्नत्वे सति स्वजन्यकार्योपदायकत्वमिदेव स्वभिन्नत्वे सति इति नापेक्षितं यदि समूह बहूनां ज्ञानयौगपद्यं यैः अङ्गीक्रियते तेषां तु स्वभिन्नत्वघटितं तत् परन्तु येषां तन्नास्ति योगपद्यं ज्ञानयौगपद्यं नास्ति तेषां मते शक्तिधी सहकारिणी इत्यत्र शक्तिज्ञानं कीदृशं सहकारिणी इत्यत्र पृथग्ज्ञानमस्ति चेत् पदज्ञानं नश्यति अतः शक्यपदज्ञानं तस्मिन् ज्ञाने एव शक्तिरपि विषयो भवति इति शक्यपद भट्टमते इदमेव भोः एवं शक्तपदज्ञानम् इत्येव ज्ञानं न पदज्ञानं प्रत्येकं भवति शक्तिज्ञानसहकारेण पदार्थस्मृतिः अनन्तरं पदज्ञानं नष्टं तर्हि शक्तिज्ञानमपि नष्टम् शक्तिज्ञानस्य कुत्र उपयोगः इति मुक्तावल्यामेव वर्तते पदार्थोपस्थितौ एव उपयोगः न तु शाब्दबोधे
एवञ्च पदार्थोपस्थितिर्जाता शक्तिज्ञानं तु शाब्दबोधं प्रति न कारणं. शक्तिज्ञानस्य सहकारणत्वम् अस्ति वा? नास्ति. भेदः अस्ति खलु अस्माकं विषयभेदेन तस्मिन्नेव. रूपान्तरेण भेदः अस्ति भोः. तद्विषयकत्वेन शक्तिविषयकत्वेन पदार्थविषयकत्वेन च भेदः आगतः एकस्मिन् कारणतावच्छेदकप्रयुक्तः भेदः अस्ति. ईग 12 आयतु वाक्यार्थविचारे मुक्ताय आगोदिल्ल एतावत्पर्यन्तम् एतावान् विचारः संवृत्तः. लोकव्यवहारम् आश्रित्य प्रामाणिकत्वेन अभिमतलोकव्यवहारम् आश्रित्य दण्डादीनामपि व्यापारद्वारा कारणीभूतानां साक्षात् कारणीभूतानां सर्वेषामपि कारणत्वम् अङ्गीकृत्य तत्र व्यापारद्वारा यानि कारणानि तानि करणानि इति एकः पक्षः, तं पक्षमाश्रित्य सन्निकर्षस्य इन्द्रियस्य च कारणत्वम्. अन्यपक्षः इन्द्रियादीनां कारणत्वमेव नास्ति, अव्यहितपूर्वाणामेव कारणत्वं. तथा न वक्तुं शक्यते. कुतः अव्ययितपूर्वस्य कारणत्वे तत्र प्रधानकारणम् इत्यादि विशेषण कारणमेव करणं, कारणस्य करणस्य च कोऽपि भेदो न सञ्जातः. कुतः अव्ययितपूर्वस्यैव कारणत्वं करणत्वमपि इति, तर्हि कारणकरणयोः भेदेव न स्यात्. कारणकरणयोः भेदः येषां सम्मतः तेषां पक्षे व्यापार द्वाराकारणानां मुख्यकारणत्वं, व्यापारस्य अवान्तरकारणत्वम् इति विभागः कृतः. ये हि साक्ष कारणं नाम अवैतपूर्वस्यैव कारणत्वे सर्वमेव करणमेव, अवैतपूर्वं सर्वं कारणं करणमिति विभागः एव न स्यात्, कथञ्चित् स्यात्. परन्तु ये साक्षात् कारणस्यैव करणत्वम् इति मते, इदानीं दण्डादीनां कारणत्वं नास्ति. किन्तु इन्द्रियसन्निकर्षस्यैव कपालद्वयसंयोगस्य इन्द्रियसन्निकर्षस्यैव करणत्वम्. इन्द्रियादीनां दण्डादीनां कारणत्वमपि नास्ति, करणत्वमपि नास्ति. अथवा तेषां कारणत्वम् अङ्गीकृत्य श्रुतं, दण्डादीनां कारणत्वम् अङ्गीकृत्य अव्ययितपूर्ववृत्तीनां करणत्वम् इति पक्षे इन्द्रियार्थसन्निकर्षस्य पदार्थज्ञानस्य न पदार्थस्य किन्तु ज्ञातपदार्थस्य पदार्थज्ञानस्य करणत्वं, पदार्थस्यापि नास्ति शब्दस्यापि नास्ति, शब्दज्ञानस्य पदार्थज्ञानस्य करणत्वम् इति इति सः पक्षः. अस्माकं तु पक्षः प्रामाणिक सर्वसिद्धलोकव्यवहारम् अङ्गीकृत्य कारणस्य मत्तु साक्षात् कारणस्य अवान्तरव्यापारद्वारा कारणस्यापि कारणत्वम् अङ्गीकृत्य व्यापारविशिष्टस्य करणत्वम् एतादृशं कारणत्वम् इति अस्माकं विभागः कृतः. तत्र करणशब्दव्यवहारः कुत्र इति चर्चा मास्तु. अस्माभिस्ति पारिभाषिकं करणत्वम् अङ्गीकृत्य प्रधान व्यापारविशिष्टस्य करणत्वम्, अन्येषां कारणत्वं पारिभाषिकं कारणत्वम् अङ्गीकृत्य अव्ययितपूर्वस्यैव कारणत्वम् इति पक्षं विवादेव नास्ति इति. यतः भवद्भाषया भवन्तः व्यवहरन्ति, अस्मद्भाषया वयं व्यवहरामः इति स्यात् विचारस्य अस्माकम् आशयः. शक्तिः अस्ति अन्विते, अत्र कारणशब्दव्यवहारः अध्यक्षस्य भाषणं मध्ये अध्यक्षस्य भाषणं मध्येन विवर्तते इदानीम्. अतः कारणशब्दव्यवहारः, करणशब्दव्यवहारः कुत्र कर्तव्यः इत्यत्र विचारः. शब्देन शब्दज्ञानेन पदार्थोपचयद्वारा शाब्दबोधः, इन्द्रियेण सन्निकर्षद्वारा कार्यं जायते. तत्र कारणं किं, करणं किं, कारणशब्दव्यवहारः कुत्र इत्यत्रैव विवादः. प्रमेये कोऽपि विवादो नास्ति. तस्मात् अस्य चर्चायाः
विस्तरेण न किमपि प्रयोजनं नास्ति. पुनूतनविचारः कोऽपि न लभ्यते. तस्मात् अत्र वैरामः. प्रमेय व्यत्यासो नास्ति. शब्द कारणशब्दस्य व्यवहारः, करणशब्दस्य व्यवहारः इति कुत्र इत्यत्रैव व्यवहारः. पदार्थज्ञानम् अपेक्षितं, पदज्ञानम् अपेक्षितं. शक्तिः कुत्र? सा शब्दस्य इदं पदार्थोपस्थ्य पदार्थेन शब्दबोधः जायते चेत् तत्र शक्तिर्नास्ति. शक्तिमन्तरशाब्दबोधः सः शक्य. परन्तु अन्वयबोधे शक्तिज्ञानम् आवश्यकम् इति. शक्तिरेव शक्तिज्ञाने शक्तिज्ञानेनैव शाब्दबोधः. अत्र शक्तिज्ञानं नास्ति, तस्मात् शाब्दबोधः नास्ति. अन्यः बोधः शाब्दबोधं प्रति शब्द शक्तिज्ञानं. शब्दस्य अन्वये शक्तिर्नास्ति. पदार्थेनैव अन्वयबोधः. पदार्थस्यैव शक्तिः. शब्दस्य शक्तिर्नास्ति. तस्मात् अयं शाब्दबोधो न. शाब्दबोध अतिरिक्तः अयम् इदं ज्ञानमिति भट्टानां पक्षः. तत्र अस्माकं चर्चा वर्तते. अन्वय अभावे शाब्दबोधं ज्ञानं न, अत्र बोधः न जायते. शक्तिज्ञानेनैव बोधतद्भावात् अयं शाब्दबोधे इति अस्माकं पक्षः. शक्तिज्ञानमन्तर अन्वयबोधो न भवति. तस्मात् शक्तिज्ञानद्वारा बोधजनेन अयं शाब्दबोधः अतिरिक्तं प्रमाणं न इति अस्माकं पक्षः. तेषां शक्तिः केवलं पदार्थे एव, अन्वये शक्तिर्नास्ति. तस्मात् अयं शाब्दबोधो न, अतिरिक्तं प्रमाणे. तत्र गौरवादि अनेकविधं गौरवम् अस्माभिः प्रतिपाद्यते. तस्य चर्चा इत्र एतावत्पर्यन्तं नास्ति, न सञ्जातः. एतावत्पर्यन्तं कारणं किं, करणं किम् इत्यत्रैव चर्चा सञ्जाता. अत्र शक्तिरस्ति वा, अन्वये शक्तिरस्ति वा, अन्वये शक्तिम् अनङ्गीकृत्य ज्ञानाङ्गीकारे प्रमाणान्तरम् अङ्गीकर्तव्यं भवति. शाब्दबोध अतिरिक्तं प्रमाणम् अङ्गीकर्तव्यं भविष्यति इति गौरवम् इति अस्माकम् अभिप्रायः. तस्मात् इदानीम् इयं चर्चा अत्रैव विरम्यते. इष्टरवर्गे भाट्टमतद ಒಂದು ಮತ ಮತ್ತು ನಮ್ಮ ದ್ವೈತ ಸಿದ್ಧಾಂತ ಇದನ್ನು ಇಟ್ಟುಕೊಂಡು ದ್ವೈತ ಉಳಿದ ಎಲ್ಲ ದಾರ್ಶನ ಎಲ್ಲರೂ ಕೂಡ ಶಬ್ದಕ್ಕೆ ಇದರಲ್ಲಿ ಶಬ್ದ ವಾಕ್ಯದ ಶಬ್ದದಿಂದ ಜ್ಞಾನ ಬರೋದು. ಭಾಟ್ಟರು ಶಬ್ದದಿಂದ ಪದಾರ್ಥ ಜ್ಞಾನ ಮಾತ್ರ, ಮತ್ತು ಅನ್ವಯ ಒಟ್ಟು ಜ್ಞಾನ ವಾಕ್ಯದಿಂದ ಬರುವ ಒಟ್ಟು ಜ್ಞಾನ. ನದಿಯ ತೀರದಲ್ಲಿ ಐದು ಹಣ್ಣು ಉಂಟು, ಈ ಶಬ್ದದಿಂದ ಬರುವ ಒಟ್ಟು ಜ್ಞಾನ ಯಾವುದು? ಬರೀ ಅದು ಶಬ್ದದಿಂದ ಬರೋದು, ಪದಾರ್ಥದಿಂದ ಬರೋದು. ನಾವು ಶಬ್ದದಿಂದಲೇ ಬರೋದು ಲೋಕದಲ್ಲಿ. ನಿನ್ನ ಶಬ್ದದಿಂದ ಈ ಜ್ಞಾನ ಬಂತು ಅಂತ ನಮಗೆ ಅನುಭವ ಬರ್ತಾ ಇದೆ. ಶಬ್ದದಿಂದ ಬರೋದು, ಅದಕ್ಕೆ ಶಬ್ದದಿಂದ ಪದಾರ್ಥ ಜ್ಞಾನ ಮಾತ್ರ ಬರೋದು. ಆ ಪದಾರ್ಥ ಜ್ಞಾನದಿಂದ ಇಡೀ ವಾಕ್ಯಾರ್ಥ ಗೊತ್ತಾಗೋದು ಅಂತ ಅವರ ಪಕ್ಷ. ಇದು ಸರಿಯಲ್ಲ. ಪ್ರಮಾಣ ಶಬ್ದ ಪ್ರಮಾಣ ಅಂತ ಎಲ್ಲರೂ ಒಪ್ಪಿದ್ದಾರೆ. ಅದರಿಂದಲೇ ಕೂಡಿಸಲಿಕ್ಕೆ ಬರುವಾಗ ಶಬ್ದಕ್ಕಿಂತ ಬೇರೆ ಪದಾರ್ಥ ಒಂದು ಪ್ರಮಾಣ ಅಂತ ಹೇಳುವುದು ವ್ಯರ್ಥ ಗೌರವ ಎಂಬುದಾಗಿ ನಮ್ಮ ಮಧ್ವಾಚಾರ್ಯರು, ವ್ಯಾಸತೀರ್ಥರು ಎಲ್ಲ ತಮ್ಮ ಗ್ರಂಥದ ಅಧಿವ್ಯಾಖ್ಯಾನದಲ್ಲಿ ತರ್ಕದಾರದಲ್ಲಿ ಸಮರ್ಥನೆ ಮಾಡಿದ್ದಾರೆ. ಅದರ ಬಗ್ಗೆ ಚರ್ಚೆ. ಈ ಚರ್ಚೆಯಿಂದ ಪ್ರಯೋಜನ ಏನು? ಭಾಟ್ಟ ಮತ ಏನು? ನಮ್ಮ ಮತ ಏನು? ಏನು ವ್ಯತ್ಯಾಸ? ಬೇರೆ ಬೇರೆ ಮತಗಳಲ್ಲಿ ಇರತಕ್ಕಂಥ ವ್ಯತ್ಯಾಸ ಏನು? ಇದನ್ನು ತಿಳ್ಕೊಳ್ಳುವುದು, ಅದರ ಜೊತೆಗೆ ವಿದ್ವಾಂಸರು ಸೇರಿ ಚರ್ಚೆ ಮಾಡುವುದರಿಂದ ಪರಸ್ಪರ ಒಂದು ಸ್ನೇಹ, ಒಂದು ಪ್ರೀತಿ ವಿಶೇಷ ಇದು ಬೆಳೀತಾ ಇದೆ. ವಿದ್ವಾಂಸರ ಸಂಪರ್ಕ ಹೆಚ್ಚು ಆದಷ್ಟು ಶಾಸ್ತ್ರದ ಬಗ್ಗೆ ಜನರಲ್ಲಿ ಜಾಗೃತಿ ಉಂಟಾಗ್ತದೆ. ಈ ದೃಷ್ಟಿಯಿಂದ ನಮ್ಮ ರುಚಿರಾಚಾರ್ಯರು ಮತ್ತು ನಮ್ಮ ಅವರ ಉತ್ಸಾಹ ಬಹಳ ಶಾಸ್ತ್ರ ಚರ್ಚೆ ಆಗಬೇಕು ಅಂತ ಅವರ ಉತ್ಸಾಹ, ರುಚಿರಾಚಾರ್ಯರ ಒಂದು ವಿಶೇಷವಾದ ಪ್ರಯತ್ನ ಆಚಾರ್ಯರು ಅಲ್ಲ ಶೀಘ್ರ ತಪ್ಪಾಯ್ ಶೀಘ್ರಾಚಾರ್ಯರ ವಿಶೇಷವಾದ ಉತ್ಸಾಹದಿಂದ ಎಲ್ಲ ವಿದ್ವಾಂಸರ ಕೂಡಿಕೆಯಿಂದ ಈ ಕಾರ್ಯಕ್ರಮ ನಡೆಯಿತು. ಮಣಿಶಾಸ್ತ್ರಿಗಳು ಇಷ್ಟು ಸರಳ, ಎಷ್ಟು ಸೌಜನ್ಯ. ನಮ್ಮ ಎಲ್ಲ ಯಾವ ಕಾರ್ಯಕ್ರಮಕ್ಕೂ ಬಂದಾಗ ಆಗಮಿಸಿ ಎಲ್ಲರ ಜೊತೆಗೆ ಸೇರಿಕೊಂಡು ಅಷ್ಟು ಸೌಹಾರ್ದದಿಂದ ಚರ್ಚೆ ಮಾಡಿ ದ್ವೈತ ಅದ್ವೈತ ವಿದ್ವಾಂಸರ ಸನೇಹ ಇದಕ್ಕೆ ಸ್ನೇಹವರ್ಧನೆಗೆ ಒಂದು ಉದಾಹರಣೆಯಾಗಿ ನಮ್ಮ ಮಣಿಶಾಸ್ತ್ರಿಗಳು ಇದ್ದಾರೆ. ಅವರನ್ನು ವಿಶೇಷವಾಗಿ ಅಭಿನಂದಿಸಿ ಆಗಮಿಸಿದ ಎಲ್ಲ ವಿದ್ವಾಂಸರನ್ನು ಕೂಡ ನಾವು ಆಗಮಿಸಿ ನಮ್ಮ
ಅಭಿನಂದನೆಯನ್ನು ಎಲ್ಲರಿಗೆ ತಿಳಿಸಿದ. Thank you.